द्वादशज्योतिर्लिङ्गस्तोत्रम् सौराष्ट्रदेशे रम्ये ज्योतिर्मयं चन्द्रकलावतंसं भक्तप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये श्रीशैलशृङ्गे विविधप्रसङ्गे शेषाद्रिशृङ्गेऽपि सदा वसन्तम् तमर्जुनं मल्लिकापूर्वमेनं नमामि संसारसमुद्रसेतुम् अवन्तिकायाम् विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योपरिरक्षणार्थं वन्दे महाकालमहासुरेशम् कावेरिकानर्मदयो नर्मदयो पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्तम् ओङ्कारमेशं शिवमेकमीडे पूर्वोत्तरे प्रज्वलिकानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मम् श्रीवैद्यनाथं तमहं नमामि याम्ये सदङ्गे तिरम्ये विभूषिताङ्गं विविधैश्च भोगे सद्भक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये महाद्रिपार्श्वे च तटे रमन्तम् संपूज्यमानं सततं मुनीन्द्रै सुरासुरैर्यक्षमहोरगाद्यै केदारमेशं शिवमेकमीडे सह्याद्रशीर्षे विमले वसन्तं गोदावरीतीरपवित्रदेशे यद्दर्शनात्पातकमाशुनाशम् तं त्र्यम्बकमीशमीडे जलराशियोगे। निभद्य सेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि यं निषेव्यमाणं पिशिताशनैश्च सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तिहितं नमामि सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापबृन्दं वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये इलापुरे रम्यविशालकेस्मिन् सम्मुल्लसन्तं च वन्दे महोदारतरस्वभावं गृष्णेश्वराख्यं शरणं प्रपद्ये ज्योतिर्मयद्वादशलिङ्गकानाम् शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्यनिजं भजेच्च इति द्वादशज्योतिर्लिङ्गस्तोत्रम्